ॐ नमो भगवते वासुदेवाय। अथ पञ्चदशोऽध्यायः। मैत्रेय उवाच। प्राजापत्यं तु तत्तेजः परतेजोहनं दिदिः दधार वर्षाणि शतं शङ्कमानासुरार्धनात्। लोके तेन हता लोके लोकपाला हतौजसः न्यवेदयन् विश्वसृजे द्वान्तव्यधिकरं दिशां। देवा ऊचुः तमयेदद्विभोवेत संविघ्नाय द्वयं वृषं न ह्यव्यक्तं भगवतः कालेनास्पृष्टवत्मनः। देवदेव जगद्धातः लोकनाथः शिखामणे परेषाम् अपरेषां त्वं भूतानाम् असि भाववित्। नमो विज्ञानवीर्याय माययेधम् उपेयुषे गृहीतगुणभेदाय नमस्ते अव्यक्तयोनये। ये त्वानन्येन भावेन भावयन्ति आत्मभावनम् आत्मनि प्रोदभुवनं परं सदसदात्मकं तेषां सुभक्वयोगानां जिदस्वाशेन्द्रियात्मनां लब्धयुष्मत्प्रसादानां न कुतश्चित् पराभवः। यस्य वाचा प्रजा सर्वा गावस्तन्त्येव यन्त्रिताः हरन्ति बलिम् आयत्ताः तस्मै मुख्याय ते नमः। स त्वं विदत्स्वशं भूमन् तमसा लुप्तकर्मणाम् अधप्रधयया दृष्ट्या आपन्नानर्हसीक्षितुम्। एष देवद्धिधेर्गर्भ ओजकाश्यपमर्पितं दिशस्तिमिरयन् सर्वा वर्धते अग्निरिवैदसी। मैत्रेय उवाच। सप्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा। ब्रह्मोवाच। मानसा मे सुधायुष्मत् पूर्वजा सनकादयः चेरुर्विहाय सा लोकान् लोकेषु विगतस्पृहाः तये गदा भगवतो वैकुण्ठस्य अमलात्मनः ययुर्वैकुण्ठनिलयं सर्वलोकनमस्कृतं वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः ये अनिमित्तनिमित्तेन धर्मेणाराधयन् हरिं। यत्र चाद्यः पुमानास्ते भगवान् शब्दगोचरः सत्वं विष्टभ्य विरजं स्वानाम्नो मृडयन् वृषः। यत्र नैश्रेयसं नाम वनं कामदुगैर्द्रुमैः सर्वऋदुश्रीभिर्विभ्राजत् कैवल्यमिव मूर्तिमत्। वैमानिकासललनाचरितानि यत्र गायन्ति लोकशमलक्षपणानि भर्तुः अन्तर्जलेनु विकसन् मधुमाधवीनां गन्धेन खण्डितधियोऽपि अनिलं क्षिपन्तः। पारावतान्यभृतसारसचक्रवाह दात्यूह हंस शुकतित्तिरिबर्हिणां यः कोलाहलो विरमते चिरमात्रमुच्चैर्बृङ्गादिभे हरिकथामिव गायमाने। मन्दारकुन्दकुरवोत्फलचम्पकार्न पुन्नाग नागभगुलाम्बुज पारिजाताः गन्धेर्चिते तुलसीहाभरणेन तस्या यस्मिन् तपः सुमनसो बहुमानयन्ति। यत्सङ्कुलं हरिपथान् अतिमात्रदृष्टैर्वैधूर्यमारगदहेममयैर्विमानैः येषां बृहत्कटितटास्मितशोभिमुख्यः कृष्णात्मनां नरज आददुरुत्स्मयाद्यैः। श्रीरूपिणी क्वनयति चरणारविन्दं लीलाम्बुजेन हरिसद्मनिमुक्तदोषा संलक्ष्यते स्फटिककुट्य उपेतहेमी सम्मार्जतीव यदनुग्रहणे अन्ययत्नः। वापीषु विद्रुमतटासु अमलामृताप्सु प्रेष्यान्वितानि च वने तुलसीभिरीशम् अभ्यर्चति स्वलकमुन्नसमीक्ष्य वक्त्रम् उच्चेषितं भगवतेति अमधाङ्गयश्रीः। यन्न व्रजन्ति अगभितो रचनानुवादा शृण्वन्ति ये अन्यविषया कुकथा मतिग्निः यास्तु श्रुता हतभगैर्नृभिरातसाराः तान् क्षिपन्ति असरणेषु तमस्सु हन्त। ये अभ्यर्थितामपि च नो नृगतिं प्रपन्नां ज्ञानं च तत्त्वविषयं सह धर्म यत्र न आराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विधतया वधमायया ते। यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे यमायुपरिणः स्पृहनीयशीलाः भर्तुर्मितः सुयशसः कथनानुराग वैक्लव्यभाष्पकलया पुलगीकृताङ्गाः तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यं
दिव्यं विचित्रविबुधाग्र्यविमानशोचिः आपुः परामुदमपूर्वम् उपेत्य योगमायाबलेन मुनयास्तदधो विकुण्डम् तस्मिन् अधीत्यमुनयः षडसज्जमानाः कक्षासमानवयसा वदसप्तमायां देवावचक्षदगृहीतगतोपरार्य केयूरकुण्डलकिरीटविटङ्गवेषौ मत्तद्विरेपवनमालिकया निवीतौ विन्यस्तयासितचतुष्टयबाहुमध्ये वक्त्रं ब्रुवाकुटिलया स्फुटनिर्गमाभ्यां रक्ते क्षणेन चमनाग्रभसं दधानौ द्वारे तयोर्निविविशुर्मिषथोरपृष्ट्वा पूर्वा यथा पुरटवज्रकपाटिकायाः सर्वत्र ते विषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहता विगता विशङ्काः तान् वीक्ष्य वादरशनान् चतुरः कुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण च अस्कलयताम् अददर्हणान्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ ताभ्यामिषत्सु अनिमिषेषु निषिध्यमानाः स्वर्हत्तमाह्यभिहरे प्रतिहारपाभ्याम् ऊचुः सुहृद्धमधिदृक्षितभङ्गईक्षत् कामानुजेन सहसा त उपप्लुताक्षाः मुनय ऊचुः को वामिहैध्य भगवत्परिचर्ययोच्चैः तद्धर्मिणां निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे गदविग्रहे वां को वात्मवत्कुहकयौ परिशङ्कनीयः न ह्यन्तरं भगवतीह समस्तकुक्षाव आत्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयो सुरलिङ्गिनो किं व्युत्पादितं हि उदरभेदिभयं यतोऽस्य तद्वाममुष्य परमस्य विकुण्डभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्ददीप्यां लोकानितो व्रजदमन्थरभावदृष्ट्या पापीयसस्त्रय इमे ऋभवोऽस्य यत्र तेषामिदीरिदमुभाववधार्य घोरं तं ब्रह्मदण्डमनिवारणमस्त्रपूगैः सद्यो हरेरनुचरावुरुबिभ्यदस्तत् पादाग्रहावपतताम् अधिकातरेण भूयात् अघोनि भगवद्भिरकारिदण्डो यो नौ हरेत सुरहेलनमप्यशेषं मावोऽनुधापकलया भगवत्स्मृतिघ्नो मोहो भवेदिह तु नौ व्रजतोरधोधः एवं तथैव भगवानरविन्दनाभः स्वानां विभूत्य सदतिक्रममार्यहृद्यः तस्मिन् ययौ परमहंस महामुनीनाम् अन्वेषणीयचरणौ चलयन् सह श्रीः तं त्वागतं प्रतिहृदौ वैगं स्वपुंभिः ते च क्षताक्षविषयं स्वसमाधिभाग्यं हंसश्रियोर्व्यजनयो शिववायुलोलत् चुप्रादपत्रशशिकेशरशीकराम्बुं कृत्स्नप्रसादसुमुखं स्पृहणीयधाम स्नेहावलोककलया हृदि संस्पृशन्तं श्यामे पृथावुरसि शोभितया श्रिया स्वश्चूडामणिं सुभगयन्तम् इवात्मधिष्ण्यं पीतांशुगे पृथुनिधं विनिविस्फुरन्त्या काञ्चालिभिर्विरुधया वनमालया च वल्गुप्रकोष्ठवलयं विनता सुतांसे विन्यस्तहस्तमितरेण दुनानमब्जम् विद्युक्षिपन्मकरकुण्डलमण्डनाः गण्डस्थलोन्नसमुखं मणिमत्किरीटं दोर्दण्डषण्डविवरे हरतापरार्घ्य हारेण कन्धरगतेन च कौस्तुभेन अत्रोपसृष्टमिति चोत्स्मितमिन्दिरायाः स्वानां धिया विरचितं बहुसौष्ठवाढ्यं मह्यं भवस्य भवतां च भजन्तमङ्गम् नेमुर्निरीक्ष्य न वितृप्तदृशो मुदाकैः तस्यारविन्दनयनस्य पदारविन्द किञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविभरेण चकार तेषां संक्षोभमक्षरजुषाम् अपि चित्तधन्वोः
ते वा अमुष्य वदनासिदपद्मकोशम् उद्वीक्ष्य सुन्दरतरादरकुन्दहासं लब्धासिषः पुनरवेक्ष्य तदीयमङ्घ्रि द्वन्द्वं न कारुणमणिश्रयणं निदद्युः पुंसां गतिं मृगयतामिह योगमार्गैर्ध्यानास्पदं बहुमतं नयनाभिरामं पौनं वपुर्दर्शयानम् अनन्यसिद्धैः औत्पत्तिकैः समगृणन् युथमष्टभोगैः कुमार ऊचुः योऽन्तर्हितो हृदि गतो विदुरात्मनां त्वं सोऽद्यैव नो नयनमूलमनन्तराधः यर्ह्येव कर्णविवरेण गुहां गतो नः पित्रानुवर्णितरः भवदुद्भवेन तं त्वां विधाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रतिरतिं रचयन्तमेषां यत्तेऽनुधावविदितैर्दृढभक्तियोगैः उग्रन्थयो हृदि विदुर्मुनयो विरागाः नात्यन्तिकं विगणयन्त्यभिते प्रसादं किन्त्वन्यदर्पितभयं ब्रुव उन्नयैस्ते येऽङ्गत्वदङ्घ्रिशरणा भवतः कथाया कीर्तन्यतीर्थयशसः कुशलारसज्ञाः कामं भवस्व वृजिनैर्निरयेषु नस्तात् चेतोलिवत्यदिनुते पथयो रमेत वाचश्च नस्तुलसिवध्यदितेऽङ्घ्रिशोभाः पूर्येत्तते गुणगणैर्यदि कर्णरन्ध्रः प्रादुश्च कर्तयदिदं पुरुहूतरूपं तेनेश निर्वृतिमवापुरलं दृशो नः तस्मायिदं भगवते नमयिद्विधेम येनात्मनां दुरुधयो भगवान् प्रतीतः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।